अथ श्रीमहालक्ष्मी सुप्रभातम्। विष्णुकान्ते महालक्ष्मी पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ शेषपर्यङ्कात् कर्तव्यम् दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द प्रिये जागृहि जागृहि। सिन्धुजे जगदम्ब त्वम् त्रिलोकी मङ्गलम् कुरु। जगन्नाथ मनःकान्ते जगदम्ब दयानिधे। पाहि पाहि शुभालोकैस्त्वदपत्यमिदम् जगत्। ओङ्कारक्षेत्रसम्भूते मातरोङ्कारविग्रहे। ओङ्कारगर्भगे देवी दयया परयावना। तव सुप्रभातमयि दुग्धसिन्धुजे भवतु प्रसन्नवदने दयामयी। द्रुहिणादिदेव बलिता कृतार्हणे श्रुतिगीयमान विभवे हरिप्रिये। त्रैलोक्यमातरखिलेश्वरि वासुदेव वक्षो विहाररसिके करुणागुणाढ्ये। स्वामिन्युपाश्रितजनेप्सितदानदक्षे भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। प्राच्यामुदेति सवितार्पितपङ्कजश्रीः विप्रा विशुद्धतनवो मुदितान्तरङ्गाः। भक्त्या कृताञ्जलिपुटास्तव धाम यान्ति भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। कोकाः प्रहृष्टमनसस्वधूपगूढाः धूका विशन्ति धरणीरुहकोटराणि। कुत्राप्यलीयत तमोभिरहो अशेषैः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। भाण्डप्रपूर्णदधिमन्थनसम्प्रवृत्तगोपीजनस्य करभूषणनादमिश्रः। गीतध्वनिस्तव यशोभिरयम् विभाति भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। ब्रह्मेश शक्रदयिताः पतिभिः सहस्वैः तद्वीक्षणम् शुभकरम् बदलब्धुकामाः। धाम त्वदीयमुपयान्ति सुवस्तुहस्ताः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। प्रेम प्रकर्षत इयम् परिलीढवत्सा धेनुस्त्वदीयकरुणेक्षणजातपोषा। त्वद्विश्वरूपविधये निहिता पुरस्तात् भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। त्वत्प्रीणनायन गृहेशत एष वाजी दन्तावलोऽपि परिबृंहितबृंहितोऽयम्। नार्यो नराश्च धृतमङ्गलवस्तु जाताः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। सुप्तोत्थिता जननि पञ्जरमध्यभाजो लीलाशुकाः सपदि भक्तपयः फलाद्याः। नामानि ते परिपठन्ति सुपावनानि भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। सत्पुण्यराशिकनिभारतभूनिवासि साधु प्रियङ्कर मनोहर दिव्यमूर्ते। आर्तार्तिहारिणि दयामयि लोकमाता भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। एलादिचूर्णघनसारविमिश्रतीर्थ सम्पूर्णकाञ्चनघटान् शिरसा वहन्तः। सन्तो विशन्ति भवनं तव वाद्यघोषैः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। क्लृप्ताह्निका श्रुतिविदः शुभशीलवृत्ताः शुद्धा इमेऽत्र भवती परिपूजनाय। त्वत्पादपद्ममुपसेव्यनुवन्ति भक्त्या भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। इन्द्राग्निधर्मपति यातु पपाशिवातयक्षेशभूतपदयोष्टदिशामधीशाः। सेवापरास्तव कृताञ्जलयो विभान्ति भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। एते ग्रहाणवरवीन्दुसुतेन्दुभौमस्वरभानुकेतुसुरगुर्वसुरार्यमन्दाः। त्वत्किङ्करास्तव पदाब्जनिषेवणोत्काः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। मन्दाकिनी जलविगाहनपूतदेहाः सन्ध्यामुपास्य ऋषयो ननु सप्तदिव्यैः। पुष्पैस्त्वदर्हणविधौ त्वरयोपयाताः भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। वाल्मीकये मुनिवराय निजोपदिष्टम् त्वत्कान्तमानसवशीकरणप्रवीणम्। गायन्नुपैति चरितम् तव नारदोऽयम् भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। स्वर्लोकनिर्वहणकर्मणि यस्य मेधाम् इन्द्रः समिच्छति सदा स गुरुः सुराणाम् धाम्नि स्थितः पठति तेऽद्य दिनस्य शुद्धिम्। भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। त्वद्वेश्मनि प्रियमहोरसि भासमान सद्रत्नदर्पण समीक्षण कैतवेन सौभ्रात्रभूमबहुमानित कौस्तुभेम्ब। भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। नानावपुंसि भजत श्रितरक्षणार्थम् पत्युः प्रियास्तदनुरूपतनोश्रयन्ति तद्धर्मसाह्यकरणाच्चरितार्चितस्वे। भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। मानातिलङ्घिमहिमैकनिकेतभूते दीनार्तिधूननचनस्वदयेन वद्ये ओङ्कारपत्तन सुभाग्यफलायितात्मन्। भो लक्ष्मि विष्णुदयिते तव सुप्रभातम्। विश्वं विभाव्य भवसागरमग्नमग्धा तद्रक्षणे करुणयात्तशुभाष्टमूर्तिम् ओङ्कारनामणिपुरे कलिताधिवासाम् पश्येम भर्तृसहिताम् शरदः शतम् त्वाम्। महालक्ष्मी सुप्रभातस्तुतिम् ये नराः शुद्धाः प्रत्यहम् सम्पठन्ति यशस्तेषाम् वाग्मिताम् वाञ्छितम् च स्वयं लक्ष्मी सुप्रसन्ना विधेयात्। वेदान्तदेशिकपदाम्बुजभक्तिभाजा श्रीराघवेण कविना सरलेन गीता श्रीसुप्रभातविषयास्तुतिरच्छ भावा लक्ष्मीं धिनोतु हरिमप्यनघा सदैषा।